उवाच विशुद्धज्ञानदेहाय त्रिवेणी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततं जाप्यतत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां नित्यं स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्ख्यामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यञ्चकारसः समाप्तिर्न च पुण्यस्य तां यदा वन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति नान्यथैषा प्रसीदति तीर्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विदायेन नित्यं जपति सुस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने न चैवाप्यटतस्तस्य भयं क्वापि न जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत यकुर्वाणो विनश्यति ततो ज्ञात्वैव संस्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तूयते सा न किञ्जनैः इति श्रीभगवत्याः कीलकस्तोत्रं सम्पूर्णम्।